श्री गुरुभ्यो नमः। हरि ओम। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। नमः शान्ताय दिव्याय सत्यधर्मस्वरूपिणे स्वानन्दामृततृप्ताय श्रीधराय नमो नमः। नमो नमो गणेशाय विघ्नेशाय नमो नमः। विनायकाय वैतुभ्यं विकृताय नमो नमः। विनायक गणाधीश सर्वदेव नमस्कृत पार्वती प्रिय विघ्नेश मम विघ्नं निवारय। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुभागं दस्तनोभिः विषेम देवहितं यदायुः स्वस्य न इन्द्रावृद्धश्रवाः। भगवतो महापुरुषस्य विष्णोराज्ञेय प्रवर्तमानस्याद्य ब्रह्मणाद्यपरार्धे श्रीहरे श्वेतवराकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतखण्डे भारतवर्षे महान्मेरोः शुभदक्षिणे पार्श्वे श्रीमद्गोदावर्याः शुभदक्षिणे तीरे गोकर्णमण्डले गोराष्ट्रदेशे भास्करक्षेत्रे सख्यपर्वते कल्याणनगर्यामस्मिन् कालव्यवहारिके प्रभवादे षष्ठे संवत्सराणां मध्ये मङ्गलकर विश्वावसुनाम संवत्सरस्य उत्तरायणे दक्षिणायणे वर्ष ऋतौ श्रावणमासे शुक्ले पक्षे अद्य पौर्णम्यां शुभतिथौ शुभवार शुभनक्षत्र शुभकर्ण एवं गुणविशेषणविशिष्टायां पुण्यायां पुण्यकाले महापुण्यशोभातिथौ यजमानस्य गोत्रोत्पन्नस्य काश्यपगोत्रोत्पन्नस्य अलकेश प्रताप सिंह नामधेयस्य मार्क नामधेयस्य क्रिस्टोफ नामधेयस्य पीटर नामधेयस्य चंद्रकला मभन्मुले नामधेयस्य काश्यपगोत्रोत्पन्नस्य उडुपी श्रीनिवास नामधेयस्य काश्यपगोत्रोत्पन्नस्य उडुपी श्रीनिवास नामधेयस्य विश्वामित्रगोत्रोत्पन्नस्य शशिकांत कड़म नामधेयस्य काश्यपगोत्रोत्पन्नस्य मार्को कारोडी नामधेयस्य काश्यपगोत्रोत्पन्नस्य SVR सुब्बाराव नामधेयस्य अत्रेयगोत्रोत्पन्नस्य जयी देशमुख नामधेयस्य जमदग्निगोत्रोत्पन्नस्य निशा देशमुख नामधेयस्य वत्सगोत्रोत्पन्नस्य सुदीप भट्टाचार्य नामधेयस्य शाण्डिल्यगोत्रोत्पन्नस्य गोपीनाथ जानी नामधेयस्य उपमन्युगोत्रोत्पन्नस्य सुचक जानी नामधेयस्य उपमन्युगोत्रोत्पन्नस्य मिलंद तापोधन नामधेयस्य तपोधन नामधेयस्य काश्यपगोत्रोत्पन्नस्य विशाल कुलश्रीस्त नामधेयस्य चारगोत्रोत्पन्नस्य प्रिया श्रीवात्सव नामधेयस्य काश्यपगोत्रोत्पन्नस्य विवेक कुलश्रीथा नामधेयस्य चारगोत्रोत्पन्नस्य अनन्या कुलश्रीत नामधेयस्य चारगोत्रोत्पन्नस्य शशिकांत कुलश्रीत नामधेयस्य चारगोत्रोत्पन्नस्य प्रतिभा कुलश्रेष्ठ नामधेयस्य काश्यपगोत्रोत्पन्नस्य अनूप तानीझा नामधेयस्य वसिष्ठ गोत्रोत्पन्नस्य शैलेश नरेन्द्र संपत् नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य स्मिता शैलेश संपत् नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य आमी शैलेश संपत् नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य भारद्वाज काश्यप गोत्रोत्पन्नस्य मेषराशि भरणी नक्षत्रे रूपाकेतन आसार नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य कामविकास नाग नामधेयस्य काश्यप गोत्रोत्पन्नस्य गोदावर्ती वेंकटसाई तेज नामधेयस्य मुरुकुल्ल गोत्रोत्पन्नस्य कोटपल्ली बाला शशिधर गौड़ नामधेयस्य कौंडिन्य गोत्रोत्पन्नस्य धनिष्ठा नक्षत्रे जयसुदास नामधेयस्य शेमंती दत्ता नामधेयस्य कन्ना कौशिक नामधेय गोत्रोत्पन्नस्य सैबाल दत्त नामधेयस्य कन्ना कौशिक गोत्रोत्पन्नस्य सत्यनारायण नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य अश्विनी नक्षत्रे मेषराशौ जातस्य तेजस परिमल मेथा नामधेयस्य काश्यप गोत्रोत्पन्नस्य श्रीकांत नामधेयस्य श्रीवत्सव गोत्रोत्पन्नस्य ओम वेंकटेश्वरराव चन्नक्षोवल गोत्रो नामधेयस्य श्रीवत्स गोत्रोत्पन्नस्य रामलक्ष्मी चन्नकेसुवुलु नामधेयस्य श्रीवत्स गोत्रोत्पन्नस्य
हरि ओम हविषा चन्नकेशवलु नामधेयस्य श्रीवत्सगोत्रोत्पन्नस्य आर्या मेहुल चट्वर नामधेयस्य काशगोत्रोत्पन्नस्य नीलाभाक्षी नामधेयस्य प्रशं पराशरं ओं चिन्तालताडिं नामधेयस्य ओं जनलीला गोत्रोत्पन्नस्य अजोय कुमार महापत्र नामधेयस्य काशगोत्रोत्पन्नस्य प्रभाती मंजरी नामधेयस्य महापुत्र नामधेयस्य काश्यपगोत्रोत्पन्नस्य अमीया कुमार महापुत्र नामधेयस्य काश्यपगोत्रोत्पन्नस्य बिन्नी कुमार महापुत्र नामधेयस्य काश्यपगोत्रोत्पन्नस्य शोभिक भट्टाचार्य नामधेयस्य शाण्डिल्य गोत्रोत्पन्नस्य मनोज मौर्य नामधेयस्य काश्यपगोत्रोत्पन्नस्य रीणा मयूर नामधेयस्य मौर्य नामधेयस्य काश्यपगोत्रोत्पन्नस्य मानसी मौर्य नामधेयस्य काश्यपगोत्रोत्पन्नस्य निधि मौर्य नामधेयस्य काश्यपगोत्रोत्पन्नस्य स्नेहलता मौर्य नामधेयस्य काश्यपगोत्रोत्पन्नस्य अंबिका प्रसाद मौर्य नामधेयस्य काश्यपगोत्रोत्पन्नस्य स्नेहा सरीन नामधेयस्य कौशायी गोत्रोत्पन्नस्य मीनू रैना नामधेयस्य काश्यपगोत्रोत्पन्नस्य ईशन वैद नामधेयस्य ओस्वाल त्रिपाठी जैन नामधेयस्य गोत्रोत्पन्नस्य अमित विशांत मौली नामधेयस्य आर्य गोत्रोत्पन्नस्य रोहित दीपक मध्यान नामधेयस्य काश्यपगोत्रोत्पन्नस्य कृति मखीजा नामधेयस्य काश्यपगोत्रोत्पन्नस्य गुंजन रोहित मध्यान नामधेयस्य काश्यपगोत्रोत्पन्नस्य भूमि महेश नामधेयस्य काश्यपगोत्रोत्पन्नस्य नयन योगेश नामधेयस्य काश्यपगोत्रोत्पन्नस्य वीणा दीपक मंड्यान नामधेयस्य काश्यपगोत्रोत्पन्नस्य साहिल रोमाल्य नामधेयस्य काश्यपगोत्रोत्पन्नस्य उज्ज्वल प्रकाश नामधेयस्य काश्यपगोत्रोत्पन्नस्य अंशुला गुप्ता नामधेयस्य काश्यपगोत्रोत्पन्नस्य प्रसाद नेहते नामधेयस्य गर्गाचार्य गोत्रोत्पन्नस्य अपर्णा रवींद्र रंगराव नामधेयस्य जमदग्नि गोत्रोत्पन्नस्य हिरण्यम वोरा नामधेयस्य मेहक वोरा नामधेयस्य नीलम नरेश वोरा नामधेयस्य आर लावेणा नामधेयस्य काश्यपगोत्रोत्पन्नस्य सौभाग्य वरधन नामधेयस्य काश्यपगोत्रोत्पन्नस्य सह कुटुंबानां क्षेमस्थैर्य विजय वीर्य अभय आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध परपुरुषार्थ सिद्ध्यर्थं अलक्ष्मी निवारणार्थं अष्टलक्ष्मी स्थैर्यता सिद्ध्यर्थं ये ग्रहाः हृष्टस्थानगताः तेषां ग्रहाणां शुभ एकादशस्थानफलाप्त्यर्थं यजमानस्य इह जन्मनि जन्म जन्मांतरेषु बाल्य कौमार यौवन वार्धक्येषु जाग्रत् स्वप्न सुषुप्ति अवस्थासु ज्ञानतो अज्ञानतश्च स्वतः परप्रेरणया च संभावितानां सर्वेषां पापानामपनोदनार्थं जन्म नक्षत्रे जन्मराशिवशात् नाम नक्षत्रे नामराशिवशात् जन्मांशवशात् जन्मानुजन्म त्रिजन्म उच्चांश नीचांश तत्तद्ग्रह वाम दक्षिण सुमुखा वेदांशवशात् सर्वतो भद्र चक्र संभूत आधार वैनाशिक सांगातिका सामुदायिका गुलिका लत्तजा रूपजा दृष्टिजा भावजा यावलोक्त चक्रवशात् जन्मराश्यांशयोः भूत भविष्यत् वर्तमानेषु शत्रु अतिशत्रु नीचातिनीचा पराजय उपप्लवादि अरिष्टस्थानस्थितग्रहाणां सकाशात् सुस्थानस्थिताफलावाप्त्यर्थम् आध्यात्मिक आदिभौतिक आदिदैविक नवनवजनित तापत्रयोपद्रवशान्त्यर्थं भौमान्तरिक्षा दिव्या महोत्पाता दुःस्वप्ना दुःशकुना दुर्निमित्ता आगामी सूचिता कंटकस्थूणा रक्तस्थूणा भूकंपा उल्कापाता ध्वजदण्डशूलसन्निपात निवृत्त्यर्थं बाह्याभ्यंतर शत्रुकृता क्रियमाणा मारणा उच्चाटना स्तंभना मोहना आकर्षणा विद्वेषणा मंत्र यंत्र तंत्र विषचोरण प्रयोगा भस्म प्रयोगा नखः प्रयोगा कूष्मांड प्रयोगा पुत्तलिका स्थापना आभिचार कृत्रिम दोष निवारणार्थं यजमानस्यापमृत्यो कालमृत्यो ध्रुवमृत्यो व्याळमृत्यो सर्वविध मृत्युकंटकदोष निवारणार्थं यजमानस्य राजभय चोरभय सर्पभय जलभय समस्तविध भय निवारण द्वारा भयत्व प्राप्त्यर्थं
ततंगत्वेन निर्विघ्नता सिद्ध्यर्थं निर्विघ्न महागणपति पूजानादनं शान्त्यर्थं पुष्ट्यर्थं तुष्ट्यर्थं अभ्युदयार्थं च ब्राह्मणैः सह स्वस्ति पुण्याः वाचनाख्यं कर्म करिष्ये तन्निर्विघ्नता सिद्ध्यर्थं गुरुगणपति स्थलदेवता प्रार्थनं करिष्ये गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः गुरवे सर्वलोकानां विषये पवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः नमः शान्ताय दिव्याय सत्यधर्मस्वरूपिणे स्वानन्दामृततृप्ताय श्रीधराय नमो नमः नमो नमो गणेशाय विघ्नेशाय नमो नमः विनायकाय वै तुभ्यं विकृताय नमो नमः गुरुगणपतिभ्यां नमः प्रार्थनां समर्पयामि शान्त ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्वरं शनैश्वरदेवताभ्यो नमः स्थलदेवताभ्यो नमः प्रार्थनां समर्पयामि ॐ अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् आपो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्वरों नादशब्दमयीं घण्टां श्रीगुरुभ्यो नमः ओं गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः गुरवे सर्वलोकानां विषये पवरोगिणां विदये सर्वविद्यानां दक्षिणामूर्तये नमः शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः नमः शान्ताय दिव्याय सत्यधर्मस्वरूपिणे स्वानन्दामृततृप्ताय श्रीधराय नमो नमः नमो नमो गणेशाय विघ्नेशाय नमो नमः विनायकाय वै तुभ्यं विकृताय नमो नमः गुरुगणपतिभ्यां नमः प्रार्थनां समर्पयामि ॐ नादशब्दमयीं घण्टां सर्वविघ्नापहारिणीं पूजयेदस्तमन्त्रेण देवस्य प्रीतिकारणात् आगमार्थं तु देवानां गमनार्थं तु रक्षतां कुरुवे कण्ठारमं नित्यं देवताह्वानलाञ्छनम् एष रक्षोहर श्रीमान् सर्वासुरविनाशनः अनेन कण्ठामभ्यर्चां वाजे त्वा मनोहरां देहो देवालयः प्रोक्तो देहो जीवः सदाशिवः तदेज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत अथ भूशुद्धिः वराह ऋषिः देवी गायत्री छन्दः भूदेवी देवता लां हृदयाय नमः लीं शिरसे स्वाहा लूं शिखायै ऊषिट् लैं कवचाय हुं लौं नेत्रत्रयाय ऊषिट् लः करतलकरपुष्टाभ्यां नमः अस्त्राय पठ भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् विष्णुशक्तितमत्तन्ने शङ्खवर्णे महीतले अनेकरत्नसम्पन्ने भूमिदेवी नमोऽस्तुते भूदेव्यै नमः प्रार्थनां समर्पयामि पृथिव्यां मेरपृष्ठऋषिः सुतलं छन्दः आदिकूर्मो देवता आसनसिद्ध्यर्थे जपे विनियोगः पृथ्वी त्वया धृता लोका देवी त्वं विष्णुनाधृता पञ्चधारय मां देवी पवित्रं कुरुचासनम् ऊर्ध्वकेशि विरूपाक्षी मां सचोणितपक्षिणी तिष्ठ देवी शिखां वन्दे चामुण्डे ह्यपराजिते इति शिखां बद्ध्वा नमो भगवते सुदर्शनाय दीप्तज्वालाय सर्वतो रक्ष रक्ष मां ज्वलज्वलदुष्टग्रहनिग्रह सहस्रारहुम्भटे तीक्ष्णदंष्ट्रमहाकाय कल्पान्तरतनोपमा भैरवाय नमस्तुभ्यम् अनुज्ञां दातुमर्हसि अथ सुमुखादीन् प्रार्थयेत् ओं सुमुखश्चैकदन्तश्चाकपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नः सस्य न जायते
शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्वरैरपि सर्वविघ्नश्चितै तस्मै श्रीगणाधिपतये नमः। सर्वेषु कार्येषु समस्तदेशेष्वशेषु कार्येषु तदेश्वरेश्वरः सर्वस्वरूपी भगवान् नादरममास्तु माङ्गल्याभिवृद्धये हरिः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्द्रवाणी तिर्मतिर्मम अनन्याश्चिन्तयन्तो माय्ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं येषां हृदिस्थ भगवान् मङ्गलायतनं हरिः। मङ्गलं भगवान् विष्णुर्मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षो मङ्गलं गरुडध्वजः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। सर्वमङ्गलदातारौ पार्वती परमेश्वरौ गणेशस्कन्दसंयुक्तौ वन्दे वाञ्छितसिद्धये। यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गलात् तयो संस्मरणात् त्वं सर्वतो जयमङ्गलम्। तदेव लग्नं सुदिनं तदैव ताराबलं चन्द्रबलं तदैव विद्याबलं दैवबलं तदैव लक्ष्मीपते तेऽङ्गिरिकं स्मरामि। ॐ श्रीलक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। सीतारामाभ्यां नमः। शचीपुरन्दराभ्यां नमः। अरुन्धदेवदुष्टाभ्यां नमः। दुर्गायै नमः। गणपतये नमः। क्षेत्रपालाय नमः। वास्तुपुरुषाय नमः। मातृभ्यो नमः। पितृभ्यो नमः। गुरुभ्यो नमः। आचार्येभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामादिदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वाभ्यो देवताभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। पूजा प्रारंभकालस्य मुहूर्तमस्ति ब्रुवन्तः ब्रुवन्तः पूजा प्रारंभकालस्य मुहूर्तो अस्तु। ओं साज्यं त्रिवर्ति संयुक्तं मन्निना योजितं मया ग्रहाणमङ्गलं दीपं त्रैलोक्यं तिमिरापः भक्त्यादीपं प्रयच्छामि देवाय परमात्मने। त्राहि मान्नरकात् घोरादिव्यज्योतिर्नमोऽस्तुते। दीपदेव्यै नमः। जलगन्धाद्युपचारपूजान् समर्पयामि। भगवतो महापुरुषस्य विष्णोराज्ञेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीहरेः श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतखण्डे भारतवर्षे महान्मेरोः शुभदक्षिणे पार्श्वे श्रीमद्गोदावर्याः शुभदक्षिणे तीरे गोकर्णमण्डले गोराष्ट्रदेशे भास्करक्षेत्रे सख्यपर्वते शालिवाहनशके अस्मिन् वर्तमानकालव्यवहारिके विश्वावसुनाम संवत्सरस्य दक्षिणायणे वर्षऋतु श्रावणमासे शुक्ले पक्षे अद्य पौर्णम्यां शुभदितौ शुभवार शुभनक्षत्र शुभकर्ण एवं गुणविशेषणविशिष्टायां पुण्यायां पुण्यकाले महापुण्यशुभदितौ पूर्वे संकल्पितप्रकारेण पूजाराधनाख्यं कर्म करिष्ये। तन्निर्विघ्नतासिद्ध्यर्थं गुरुगणपति प्रार्थनं करिष्ये। गुरुब्रह्मा गुरुगुरवे सर्वलोकानां वितते भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। गणानां त्वा गणपतिं अवामहे कविं कवीना उपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्। निर्विघ्नमहागणपतये नमः। भूः भुवः सुवः भूर्भुवः स्वः आवाहयामि स्थापयामि पूजयामि। आवाहित गणपतये नमः। ध्यायामि ध्यानं समर्पयामि। आवाहयामि रत्नमय सिंहासनं समर्पयामि। पादारविन्दयोः पाद्यं समर्पयामि। हस्तेषु अर्घ्यमर्घ्यं समर्पयामि। मुखे आचमनीयं समर्पयामि। स्नापयामि स्नानम्। ओं भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः
स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनोभिः व्यशेम देवहितं यदायुः स्वस्य न इन्द्रा वृद्धश्रवाः स्वस्य नः पूषा विश्ववेदाः स्वस्य नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्य न बृहस्पतिर्ददातु ॐ शान्तिः शान्तिः शान्तिः। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोजानमवशिष्यम् अपश्चात्तात् अपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवजोर्ध्वात्तात् अवातरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादीं पूर्वमुच्चार्य वर्णादीं स्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं तकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निजर्गायत्री छन्दः श्रीमन्महागणपतिर्देवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुरहस्तं पाशमङ्कुशधारिणं रतं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैर्सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृते पुरुषात्तरम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमतपतये नमस्ते स्थलम्बोदराय कदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरवरदमूर्तये नमो नमः। एतदरवशीर्षंयोदीते सब्रह्मभूयाय कल्पते स सर्वत्र सुखमेधते स पञ्चमहापापात्रमुच्यते सायमदय्यानो दिवसकृतं पापं नाशयति प्रातरदीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयञ्जानो पापो पापो भवति सर्वत्रादीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमदर्वशीर्षमशुष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनाध्यय्यं काममधीते तन्तमनेन साधयेत अनेन गणपतिमभिषिञ्चति सभा आज्ञे भवति चतुष्टामनश्चं जपति स विद्यावान् भवति यो मोदकसहस्रेण यजति समाञ्चितफलमाप्नोति यस्साज्यस्समिद्धिर्यजते स सर्वं लभते अष्टौ ब्राह्मणां सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वाजत्वा सिद्धमन्त्रो भवति महाविघ्नात्रमुच्यते महादोषात्रमुच्यते महापापात्रमुच्यते महाप्रत्यवायात्रमुच्यते स सर्वविद्भवति
य एवं वेद इत्युपनिषत् सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै ओम शान्तिः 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 स्नानं समर्पयामि स्नानानन्तरे पुनराचमनीयं समर्पयामि वस्त्र उपवीत आभरणार्थे कुसुमाक्षतान् समर्पयामि हरिद्रामङ्गले काले गृहीता मुनिदैवतैः मातर्ग्रहाण संस्तिग्नामुखचन्द्रानुरञ्जनीं कुङ्कुमं सर्वसौभाग्यं सूचकं भालभूषणं स्वीकुरुष्व जगन्मातर्जपाकुसुमसन्निभं कुङ्कुमचूर्णं समर्पयामि अक्षतान्दबलाकारान् चाले तुण्डलमिश्रितान् गणेशाय नमस्तुभ्यम् अक्षतां प्रतिगृह्यताम् अक्षतान् समर्पयामि निर्विघ्नमहागणपतये नमः अथ नाम पूजां करिष्ये ओम ओम विनायकाय नमः विघ्नराजाय नमः गौरीपुत्राय नमः गणेश्वराय नमः स्कंदाग्रजाय नमः अव्ययाय नमः पूताय नमः दक्षाध्यक्षाय नमः द्विजप्रियाय नमः अग्निगर्भच्छिदे नमः इंद्रश्रीप्रदाय नमः वाणीबलप्रदाय नमः सर्वैश्वर्यप्रदाय नमः शरवतनयाय नमः शरवप्रियाय नमः सर्वात्मकाय नमः सृष्टिकर्त्रे नमः देवानिकार्चिताय नमः शिवाय नमः शुद्धाय नमः बुद्धिप्रियाय शांताय नमः ब्रह्मचारिणे नमः गजाननाय नमः द्वैमातुराय नमः मुनिस्तुत्याय नमः भक्तविघ्नविनाशकाय नमः एकदन्ताय नमः चतुर्बाहवे नमः शक्तिसंयुताय नमः चतुराय नमः लंबोदराय नमः शूर्पकर्णाय नमः हेरम्बाय नमः ब्रह्मवित्तमाय नमः कालकालाय नमः ग्रहपतये नमः कामिने नमः सोमसूर्याग्निलोचनाय नमः पाशाङ्कुशधराय नमः चण्डाय नमः गुणातीताय नमः निरञ्जनाय नमः अकल्मषाय नमः स्वयं सिद्धार्चितपदाय नमः बीजापूरकाय नमः अव्यक्ताय नमः गदिने नमः वरदाय नमः शाश्वताय नमः कृतिने नमः विद्वत्प्रियाय नमः वीतभयाय नमः चक्रिणे नमः इक्षुचापद्रुते नमः अब्जोत्पलकराय नमः श्रीदाय नमः श्रीहेतवे नमः स्तुतिहर्षिताय नमः कुलाद्रिवृते नमः जटिने नमः चंद्रचूडाय नमः अमरेश्वराय नमः नागयज्ञोपवीतिने नमः श्रीकंठाय नमः रामार्चितपदाय नमः ओम रतिने नमः स्थूलकंठाय नमः त्रैर्कर्त्रे नमः ओम स्थूलकंठाय नमः त्रैर्कर्त्रे नमः सामघोषप्रियाय नमः पुरुषोत्तमाय नमः स्थूलतुंडाय नमः अग्रगण्याय नमः ग्रामण्ये नमः गणपाय नमः स्थिराय नमः वृद्धाय नमः सुभगाय नमः शूराय नमः वागीशाय नमः सिद्धिदाय नमः दूर्वाबिल्वप्रियाय नमः कान्ताय नमः पापहारिणे नमः कृतागमाय नमः समाहिताय नमः वक्रतुण्डाय नमः श्रीप्रदाय नमः सौम्याय नमः भक्ताकाङ्क्षितदायकाय नमः अच्युताय नमः केवलाय नमः सिद्धाय नमः सच्चिदानन्दविग्रहाय नमः ज्ञानिने नमः मायायुक्ताय नमः दान्ताय नमः ब्रह्मेष्ठाय नमः भयवर्जिताय नमः प्रमुक्तदैत्यभयदाय नमः व्यक्तमूर्तये नमः अमूर्तकाय नमः पार्वतीशङ्करोत्सङ्गकेलनोत्सवलानाय नमः समस्तजगदाधाराय नमः परमूषकवाहनाय नमः रुष्टस्तुत्याय नमः प्रसन्नात्मने नमः सर्वसिद्धिप्रदायकाय नमः श्रीमन्महागणपतये नमः नाम उपचार पूजान् समर्पयामि निर्विघ्नमहागणपतये नमः धूपम् आघ्रापयामि ओम मनस्पतिरसोत्तन्न गन्धाढ्यो धूपोत्तमः
आघ्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां दशाङ्गं गुग्गुलं धूपं सुगन्धं च सुमनोहरं कपिलाग्रतसंयुक्तं धूपोऽयं प्रतिगृह्यतां वनस्पतिधूपं समर्पयामि धूपानन्तरे प्रत्यक्ष ज्वलिता दीपं दर्शयामि निवेदनार्थे प्रोक्षा परिशिष्टा मण्डलं कृत्वा तदुपरि नैवेद्यपात्रे निधाय ओम अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः निर्विघ्नमहागणपतये नमः कदलीफलनैवेद्यं निवेदयामि ओं प्रथमात्मने नमः स्वाहा द्वितीयात्मने नमः स्वाहा तृतीयात्मने नमः स्वाहा तुरीयात्मने नमः स्वाहा पंचप्राणात्मने नमः स्वाहा कृपया परिगृह्यतां निर्विघ्नमहागणपतये नमः स्थापित नैवेद्यं विसर्जयामि पूगीफलसमायुक्तं नागवल्लीधरीरथं चूर्णं कर्पूरसंयुक्तं ताम्बूलं प्रतिगृह्यतां हिरण्यगर्भाय नमः सुवर्णपुष्पदक्षिणान् समर्पयामि निर्विघ्नमहागणपतये नमः कर्पूरमङ्गलनीराजनं करिष्ये ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि कर्पूरदीपं सुमनोहरं प्रभो ददामि देवेश वरप्रसीद भो पापान्तकालं दुरितन्निवारय प्रज्ञानदीपं मनसः प्रदीपय मङ्गलनीराजनं समर्पयामि देवतारक्षाञ्जरसा गृह्णामि हर नमः पार्वतीपतये हर हर महादेव राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समें कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः पर्याप्त्या अनन्तरायाय सर्वस्थोमोतिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य चित्यै सर्वमेव तेनाप्नोति सर्वं जयति यो वेदादौ सुरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्वमहेश्वरः निर्विघ्नमहागणपतये नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां गणनायक आत्मप्रदक्षिणनमस्कारान् समर्पयामि एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् निर्विघ्नमहागणपतये नमः प्रसन्नार्घ्यं समर्पयामि निर्विघ्नमहागणपतये नमः प्रार्थनं करिष्ये ॐ मुदाक्करात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतं सकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितात्कभास्वरम् नमः सुरारिनिर्झरं नतादिकापधुर्धरम् सुरेश्वरं निदेश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्तरं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेदरोदरं वरं वरेबमत्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं
मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणम् धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय क्रन्तनम् हृदन्तरे निरन्तरम् वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योन्महम् प्रजल्पतिः प्रभातके हृदि स्मरं गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्ट्रभूतिमभ्युपैति सोचिरात् जय गणेश जय गणेश जय गणेश पाहि मां जय गणेश जय गणेश जय गणेश रक्ष माम् ॐ गणेश रक्ष माम् श्रीं गणेश पाहि माम् निर्विघ्नमः गणपतये नमः अनया पूजया भगवान् सर्वात्मकः विघ्नहर्ता विघ्नकर्ता श्रीमन् महागणपतिः प्रीयताम् अथ क्षेत्राधीश्वरं प्रार्थयेत् ॐ एकं खड्वाङ्गहस्तं भुजगपरिवृतं पाशमेकं त्रिशूलं कापालं खड्गहस्तं डमरुकसहितं वामहस्ते पिनाकं चन्द्रार्धाङ्गेतुमालान् नरशिरवपुषं सर्पयज्ञोपवीतं कालं कालान्तकालं तव दुरितहरं क्षेत्रपालं नमामि वास्तुपुरुष नमस्तेऽस्तु भूषय्या निरतः प्रभो ग्रहेऽस्मिन् धनदा समृद्धिं कुरु सर्वदा क्षेत्रपालवास्तोष्पतिभ्यां नमः प्रार्थनान् समर्पयामि शान्त्यर्थं पुष्ट्यर्थं तुष्ट्यर्थम् अभ्युदयार्थं च ब्राह्मणैः सह स्वस्ति पुण्याः वाचनाख्यं कर्म करिष्ये ॐ महीद्यो पृथिवी जनं यज्ञं विमक्षतां निरतान्नो मरीमभिः ओषधयः संवदन्ते सोमेन साराज्ञा यस्मै करोति ब्राह्मणस्तकं राजन् पारयामसि आजिग्रकलशं ह्यरुदारापयस्वत्यात्वा विषस्सिन्धवः गन्धद्वारान्दुरादर्शान् नित्यपुष्टाङ्करीषिणीं ईश्वरेकं सर्वभूतानां त्वामेवोपह्वये श्रियं काण्डात् काण्डात् पुरोहन्ति पुरुषः पुरुषः परि एवानो दूर्वे प्रतनुसहस्रेण शतेन च अश्वत्थेवो निशतनं वर्णेवो वसतिः कृता गोपायेत् किल सतयत्सनवतपूरुषं याः फलिनीर्या अपलाः पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूदास्तानो मुञ्चन्त्वगुम्मसः बृहस्पते जुषस्वनो हव्यानि विश्वदेव्या राहुरत्नानि दाशुदे अग्नेरेतश्चन्द्रकं हिरण्यम् अभ्यः सम्भूतमूर्तं प्रजासु तत्सम्बरन्नुत्तरतो निदाय अतिप्रयच्छन्दुरितिन्तरेयम् इवा सुवासाः परिवीतागात् सौश्रेयान् भवति जायमानः तन्दीरात् कवयौन्नयन्ति स्वादियो मनसा देवयन्तः ऊर्णादर्विपरापत सुपूर्णा पुनरापद
स्वस्नेव विक्रीणावः इशमूर्जकं शतकृतो तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशा आस्तेजमानो हविर्भिः अहेडमानो वर्णेह पौद्रशकं समान आयुः प्रमोषीः कलशयोः भुवः भूः भुवः सुवः भूर्भुवस्वः वर्णम् आवाहयामि स्थापयामि पूजयामि वरुणाय नमः लं पृथिव्यात्मने नमः गन्धं कल्पयामि हम् आकाशात्मने नमः पुष्पं कल्पयामि यं वायुवात्मने नमः धूपं कल्पयामि रं तेजोमयात्मने नमः दीपं कल्पयामि ॐ अमृतात्मने नमः नैवेद्यं कल्पयामि ॐ परमात्मने नमः पंचोपचारपूजान् समर्पयामि पुनः कलशं सृष्ट्वा देवता भावयेत् कलशस्य मुखे विष्णो कंठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तुदागरात् सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदो ह्यधर्मणः अंगैश्रयिताः सर्वे कलशान्तसमाश्रिताः अत्र गायत्री सावित्री शान्तिः पुष्टिकरी तथा आयान्तु कर्मशुद्ध्यर्थं दुरितक्षयकारकाः सर्वे समुद्राः सरतस्तीर्थानि नदनानुदाः गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु गंगाद्याः सर्वे तीर्थदेवताः अत्र सन्निहिताः सन्तु मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव इत्याशुचो गृहीत्वा ब्राह्मणहस्ते जलं ददाति शिवा आपः सन्तु सन्तु शिवा आपः गन्धादिसकलाराधनैस्वर्चितम् अस्तु यं कृत्वा सर्ववेदयज्ञक्रियाकर्मणा शुभाशोभनाः प्रवर्तन्ते तमः ओंकारमादिं कृत्वा भवद्भिर्जातः पुण्याहं वाचयिष्ये वाच्यताम् ओम इडादे बहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्ता मदानिशकुंशिषद्विश्वे देवास्सो उक्तवाचः पृथिवीमातर्मामायिकुं सेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ओम शान्तिः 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 उत्तरकलशमादाय कलशधारको मनः समाधीयतां समाहितमनसः स्मः प्रसीदन्तु भवन्तः प्रसन्नाः स्मः ॐ शान्तिरस्तु पुष्टिरस्तु तुष्टिरस्तु वृद्धिरस्तु आयुष्यमस्तु आरोग्यमस्तु शिवङ्करमास्तु कर्मसिद्धिरस्तु इष्टसम्पदस्तु पुत्रसम्पदस्तु सरस्वती सम्पदस्तु अहरहराभिवृद्धिरस्तु ॐ यत्पुण्यन्नक्षत्रं तद्वत्कुर्वेद पुरुषं यदा वै सूर्य उदेति अत नक्षत्रन्नेति यावति तत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावति कुर्वेत कार्ये स्यात् पुण्याः एव कुरुते तानि वा एतानि यान् देवनक्षत्राणि तेषु कुर्वेत कार्ये स्यात् पुण्याः एव कुरुते ओम मह्यंजदा कुटुंबिने महाजनानाय नमस्कुर्वाणाय आशीर्वचनोपेक्षमाणाय अद्य करिष्यमाणा संकल्पितहवनाख्ये कर्मण ओम पुण्याहं भवन्तो ब्रुवन्तो ओम पुण्याहं भवन्तो ब्रुवन्तो ओम पुण्याहं भवन्तो ब्रुवन्तो ओम पुण्याहं ओम स्वस्ति न इन्द्र वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्ददातु अष्टौ देवावसवः सौम्यासः चतुस्रो देवीरजरास्रविष्टाः ते यज्ञं वा आन्तर्यतः परस्तात् संवत्सरेण ममृतग्गः स्वस्ति मह्यंजदा कुटुंबिने महाजनानाय नमस्कुर्वाणाय आशीर्वचनोपेक्षमाणाय अद्य करिष्यमाणा संकल्पितहवनाख्ये कर्मणा ओम स्वस्ति भवन्तः ब्रुवन्तो आयुष्मते स्वस्ति ओम स्वस्ति भवन्तः ब्रुवन्तो आयुष्मते स्वस्ति ओम स्वस्ति भवन्तः ब्रुवन्तो आयुष्मते स्वस्ति ओम वृद्ध्यास्म हव्ये नमसोपसद्य मित्रं देवं मित्रदेयन्नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेन शरदः सवीराः त्रीणि त्रीणि वै देवानां वृद्धानि त्रीणि चन्दाकूंसि त्रीणि सवनानि त्रय इमे लोकाः
हृद्यामेव तद्वीर्य येषु लोकेषु प्रतिष्ठति मह्यञ्जिता कुटुम्बिने महाजनानाय नमस्कुर्वाणाय आशीर्वचनोपेक्षमाणाय अद्य करिष्यमाणा संकल्पित हवनाख्ये कर्मणा ओं वृद्धिं भवन्तो ब्रुवन्तो कर्म वृद्ध्यतां वृद्धिः समृद्धिः शुक्रांगारक बृहस्पति सोमसहितादित्यपुरोगाः प्रीयन्तां तिथिकरणमुहूर्त नक्षत्र दिग्देवताः प्रीयन्तां शान्तिः पुष्टिः तुष्टिश्चास्तु कलशजलं मन्योन्यं सग्गस्राव्य तज्जलं पात्रान्तरे निनीय तत्र हिरण्यन्निधाय यजमानस्य प्रोक्षेयुः ॐ येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोऽध्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सामा पुनातु सोमः स्वस्यावरणस्य नीचा यमो राजा प्रवृणाभिः पुनातु मां जातवेदा मूर्च्छेन्द्या पुनातु तच्छंयोरावृणीमहे गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु वेशजं शन्नो अस्तु द्विपदे चतुष्पदे वरुणाय नमः देवताभ्यो नमः स्नानं देवताभ्यो नमः शान्तिः पुष्टिस्तुष्टिश्चास्तु वरुणाय नमः महागणपतये नमः पुनः पूजां करिष्ये ॐ लं पृथिव्यात्तने नमः गन्धं कल्पयामि हम् आकाशात्तने नमः पुष्पं कल्पयामि यं वायुवात्तने नमः धूपं कल्पयामि रं तेजोमयात्तने नमः दीपं कल्पयामि ॐ ऋतात्तने नमः नैवेद्यं कल्पयामि ॐ परमात्तने नमः पंचोपचारपूजां समर्पयामि देवताभ्यो नमः पंचोपचारपूजां समर्पयामि यान्तु देवगणाः सर्वे पूजामादाय मत्कृताम् इष्टकाम्यार्थसिद्ध्यर्थं पुनरागमनाय च महागणपतये नमः वरुणाय नमः यथास्थानम् उद्वासयामि क्षेमाय पुनः सन्दर्शनाय च ॐ अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरः शुचिः ॐ प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् आपो ज्योतिर्सोमृतं ब्रह्मभूर्भुवस्वरोम् ॐ नादशब्दमयीं घण्टां सर्वविघ्नापहारिणीं पूजयेदस्तमन्त्रेण देवस्य प्रीतिकारणात् आगमार्थं तु देवानां गमनार्थं तु रक्षतां पूर्वे कण्ठारवं नित्यं देवताह्वानलाञ्छनम् एष क्षोहर श्रीमान् सर्वासुरविनाशनः अनेन कण्ठामभ्यर्चां वाजयेत्वा मनोहरां देहो देवालयः प्रोक्तो देहो जीवः सदाशयः तदेद्यज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् अदभूशुद्धिः वराह ऋषिः देवी गायत्री छन्दः भूदेवी देवता विष्णुशक्तिनमत्पन्ने शङ्खवर्णे महीतले अनेकरत्नसम्पन्ने भूमिदेवी नमोऽस्तुते भूदेव्यै नमः प्रार्थनां समर्पयामि धृता देवित्वं विष्णुनाधृता पंचधारय मां देवी पवित्रं गुरुशासनम् ऊर्ध्वकेशविरूपाक्षी मां सुशोणितपक्षिणी तिष्ठदेवी शिखां वन्दे चामुण्डे ह्यपराजिते इति शिखां बद्ध्वा अहिर्बुद्धऋषिः अनुष्टुप्छन्दः श्रीसुदर्शनचक्रस्वरूपी महाविष्णुर्देवता अचक्राय स्वाङ्गुष्ठाभ्यां नमः हृदयाय नमः विचक्राय स्वातर्जनेभ्यां नमः शिरसे स्वाहा सुचक्राय स्वामध्यमाभ्यां नमः शिखायूषड द्विचक्राय स्वानामिकाभ्यां नमः कवचाय हुम् संचक्राय स्वाकनिष्ठिकाभ्यां नमः नेत्रत्रयायूषड ज्वालाचक्राय स्वाकरतलरुष्ठाभ्यां नमः अस्त्राय पट ऊर्ध्वस्वरोमिति दिग्बन्धः ध्यानम् अभ्याद्भास्कर सुप्रभाभिरखिलाभाभिर्दिशो भासयन् भीमाक्षस्फुरदट्टः सविलसद्दंष्ट्रा प्रदीप्ताननः
दौर्भिश्चक्रधरौ गदाब्जंसलः प्राशांश्च पाशाङ्कुशान् बिभ्रत्पिङ्गशिरोरुहांश्च भगवान् चक्राभिधानो हरिः नमो भगवते चक्राय चक्रमूर्तिधराय सेनाधिपतये सहस्रारहुं फट् नमश्चक्राय स्वाहुं फट् स्वाहा ऐन्द्रियदिशं चक्रेण बध्नामि ओं नमश्चक्राय स्वां फट् स्वाहा आग्नेयदिशं चक्रेण बध्नामि नमश्चक्राय स्वां फट् स्वाहा याम्यादिशं चक्रेण बध्नामि ओं नमश्चक्राय स्वां फट् स्वाहा निवृत्तिदिशं चक्रेण बध्नामि नमश्चक्राय स्वां फट् स्वाहा वारुणीदिशं चक्रेण बध्नामि नमश्चक्राय स्वां फट् स्वाहा वायव्यदिशं चक्रेण बध्नामि नमश्चक्राय स्वां फट् स्वाहा कौबेरीदिशं चक्रेण बध्नामि नमश्चक्राय स्वां फट् स्वाहा ईशानीदिशं चक्रेण बध्नामि नमश्चक्राय स्वां फट् स्वाहा ऊर्ध्वदिशं चक्रेण बध्नामि नमश्चक्राय स्वां फट् स्वाहा धरादिशं चक्रेण बध्नामि नमश्चक्राय स्वां फट् स्वाहा वान्तरिशं चक्रेण बध्नामि नमो भगवते सुदर्शनाय दीप्तज्वालाय सर्वतो रक्ष रक्ष मां ज्वलज्वलदुष्टग्रहनिग्रह सहस्रारहुं फट् तीक्ष्णदंष्ट्रमहाकाय कल्पान्तरतनो भव भैरवाय नमस्तुभ्यं अनुज्ञान् दातुमर्हसि अथ सुमुखादीन् प्रार्थयेत सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्वरैरपि सर्वविघ्नश्चिते तस्मै श्रीगणाधिपतये नमः सर्वेषु कार्येषु समस्तदेशेष्वशेषु कार्येषु ततेश्वरेश्वरः सर्वस्वरूपी भगवान् नादरममास्त्वमाङ्गल्याभिवर्धये हरिः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवाणि तिर्मतिर्म मम अनन्याश्चिन्तयन्तो ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेममहाम्यहं स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्य तेषाममङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः मङ्गलं भगवान् विष्णुर्मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षो मङ्गलं गरुडध्वजः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते सर्वमङ्गलदातारौ पार्वती परमेश्वरौ गणेशस्कन्दसंयुक्तौ वन्दे वाञ्छितसिद्धये यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला त्रयो संस्मरणात् पुंसान् सर्वतो जयमङ्गलं तदेव लग्नं तेनं तदैव ताराबलं चन्द्रबलं तदैव विद्याबलं दैवबलं तदैव लक्ष्मीपतये तेङ्गिरिकं स्मरामि ॐ श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः सीतारामाभ्यां नमः शुचिपुरन्दराभ्यां नमः अरुन्धतीवतुष्टाभ्यां नमः दुर्गायै नमः गणपतये नमः क्षेत्रपालाय नमः वास्तुपुरुषाय नमः मातृभ्यो नमः पितृभ्यो नमः गुरुभ्यो नमः आचार्येभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामादिदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वाभ्यो देवताभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः पूजा प्रारंभकालस्य मुहूर्तमस्य प्रवन्त पूजा प्रारंभकालस्य मुहूर्तो अस्तु पूर्वोच्छरितफल एवं गुणविशेषणविशिष्टायां पुण्यायां पुण्यकाले महापुण्यशुभतिथौ पूर्वे संकल्पितप्रकारेण कलशाराधनाख्यं कर्म करिष्ये तन्निर्विघ्नता सिद्ध्यर्थं गुरुगणपतिः प्रार्थनं करिष्ये नमो गुरुभ्यो गुरुपादुकाभ्यो नमः परेभ्यः परपादुकाभ्यः आचार्यसिद्धेश्वरपादुकाभ्यो नमोऽस्तु लक्ष्मीपतिपादुकाभ्यः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनापमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् आवाहितदेवता ॐ महागणपतये नमः श्रीगुरवे नमः प्रार्थनान् समर्पयामि गन्धादीन् धारयन्नस्ते मूर्ध्निस्तस्य विनिक्षपेत
अच्युतोऽहं अनन्तोऽहं ब्रह्मात्मज्ञानपूर्वकं यो वेदादौ सुरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः महेश्वरः तस्यां मध्ये परमा आत्मा व्यवस्थितः सब्रह्म स शिवः स हरिस्सेन्द्रः सूक्ष्मरः परमस्वराट् ओम अतलाय नमः वितलाय नमः सुतलाय नमः तलातलाय नमः रसातलाय नमः महातलाय नमः पातालाय नमः ऊर्लोकाय नमः उवर्लोकाय नमः स्वर्लोकाय नमः महर्लोकाय नमः जनोलोकाय नमः तपोलोकाय नमः सत्यलोकाय नमः चतुर्दशभुवनाधीश्वराय नमः शीर्षशोग्राय उत्तरश्चण्डेश्वराय नमः इति विसर्जयेत् मण्डपाश्रितदेवताभ्यो नमः प्रार्थनान् समर्पयामि पूर्वद्वारे द्वार्षीन् महादात्रेन् महाविदात्रेन् दक्षिणद्वारे द्वार्षीन् महाशङ्करनिधयेन् पुष्पनिधयेन् पश्चिमद्वारे द्वार्षीन् महाजयायन् महाविजयायन् उत्तरद्वारे द्वार्षीन् महाशङ्करनिधयेन् पुष्पनिधयेन् द्वारपालकपूजान् समर्पयामि नवशक्तिदेवताभ्यो नमः प्रार्थनान् समर्पयामि ओम महीद्यौ पृथिवी जनयज्ञं यमक्षतां विमृतान्नो मरीमभिः ओषधयः सम्बन्धे सोमेन साराज्ञा यस्मै करोति ब्राह्मणस्तकं राजन् वारयामसि आजिग्रकलशं मह्यरदारापयः सत्यात्वाभिषस्सिन्धवः समुद्रविवसन्दागोन्गन्धद्वारान्तरादर्शा नित्यपुष्टाङ्करेषिणीं ईश्वरेकं सर्वभूतानां त्वाम्योपह्वये श्रियम् काण्डात् रोहन्ति पुरुषः परि एवानो दूर्वे प्रतनुशास्त्रेण शतेन च अश्वत्थेवो निशतनं पर्णेवो वसतिः कृता गोबायेत्किला सतयत्सनपत पूरुषं याः पलिनीर्या अपलाः पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूदास्थानो मुञ्चन्त्वकुम्भसः बृहस्पतिर्स्वनव्यानि विश्वदेव्या रासुरत्नानि दाचुषे अग्नेरेतश्चन्द्रकं हिरण्यम् अद्भ्यः सम्भूतमृतं प्रजासु तत्सम्रन्नुत्तरतो निधाय अतिप्रयच्छन्दुरिनिन्दरेयं विवासुवासाः परिवीतागात् तौ श्रेयान् भवति जायमानः तन्दीरातकवयं नयन्ति स्वादियो मनसा देवयन्तः पूर्णादरविपरापद सुपूर्णा पुनरापद वस्नेव विक्रीणावः इशमोर्जगं शतक्रतो तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशा आस्ते च मानो हर्भिः अहेडमानो वर्णेः बौद्धशकं समानाय प्रमोषीः कलशयोः भूः भुवः सुवः भूर्भुवस्वः वर्णम् आवाहयामि स्थापयामि पूजयामि वरुणाय नमः लं पृथिव्यात्मने नमः गन्धं कल्पयामि अम् आकाशात्मने नमः पुष्पं कल्पयामि यं वायुवात्मने नमः धूपं कल्पयामि रं तेजोमयात्मने नमः दीपं कल्पयामि ऊर्ध्वात्मने नमः नैवेद्यं कल्पयामि पं परमात्मने नमः पञ्चोपचारपूजान् समर्पयामि पुनः कलशं स्पृष्ट्वा देवता भावयेत् कलशस्य मुखे विष्णो कंठे रुद्रः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्वदाः कुक्षौ तु सागरात् सर्वे सप्तद्वीपा वसुन्धर ऋग्वेदोत यजुर्वेदः सामवेदो ह्यथर्वणः अंगैषयिताः सर्वे कलशान्तु समाश्रिताः अत्र गायत्री सावित्री शान्तिः पुष्टिकरी तथा आयान्तु कर्मशुद्ध्यर्थं दुरितक्षयकारकाः सर्वे समुद्रा सर्वस्तीर्थानि नदाः गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु गंगाद्याः सर्वे तीर्थदेवताः अत्र सन्निहिताः सन्तु क्रमेण देवता आवाहनं करिष्ये ओम मा सत्येन रसा वर्तमानो निवेशयन्नमर्तं मर्त्यं च हिरण्येन सवितारुतेन देवो याति भुवनानि पश्यन् अग्निं दोतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सकृतं येषामीशे पशुपतिः पशूनां चतुष्पदां मुजद्विपदां निष्क्रेतो यज्ञं भागमेतु राजस्पोषा यजमानस्य सन्तु अधिदेवता प्रत्यधिदेवता समेताय भूः भुवः सुवः भूर्भुवः सुवः
सूर्यग्रहमावाहयामि स्थापयामि पूजयामि। ॐ आप्यायस्वतमेतते विश्वतस्वमवृष्ण्यं भवावाजस्य संगते अप्सु मे सोमो अब्रवीतन्तर्विश्वाणि वेशज अग्निं च विश्वशम्भुवमापस्य विश्ववेशजैः गौरीर्मिमाय सलिलानि तक्षद्येकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूवशे सहस्रा अक्षरा परमेभ्यमन्न अधिदेवता प्रत्यधिदेवता समेताय भूः भुवः सुवः भूर्भुवः स्वः शनैश्वरम् ॐ चन्द्रग्रहम् आवाहयामि स्थापयामि पूजयामि। ॐ अग्निर्मोर्धादिवक्ककुः प्रतिः पृथिव्या अयम् अपागं रेतागं शुचिन्वति सोना प्रतिविभवानक्षरा निवेशनी यच्छानः शरमसप्रदाः क्षेत्रस्य पते बतुमन्तन्तमूर्म्यं तेन ऋतयो अस्मासु दक्ष्व मदक्षतं घृतमिव सुपूतमर्तस्य नः पतयो मृडयन्तु। अधिदेवता प्रत्यधिदेवता समेताय भूः भुवः सुवः भूर्भुवः स्वः अंगारकग्रहमावाहयामि स्थापयामि पूजयामि। ॐ उद्भुज्य स्वाग्ने प्रतिजारक्ष्ये नमष्टापूर्ते शकंसतयतामेञ्च पुनः गृह्णग्स्वा पितरीमानमन्वादागं चेत्त्वैतन्तमेतम् एवं विष्णोर्नकं वीर्याणि प्रवोचय्यः पार्थिवानि मिमे रजागुं सियोस्तवायुतुत्तरगुं सतस्तं विचक्रमाणस्त्रेदो ऋगायः विष्णोर्ललाटमसि विष्णो पृष्ठमसि विष्णो स्त्रे स्तो विष्णोस्योरसि विष्णो रोमसि वैष्णवमसि विष्णवे त्वा अधिदेवता प्रत्यधिदेवता समेताय बुधग्रहाय इदं नमः। ॐ बृहस्पतये अधिअधर्योरः आद्यपद्यवादिकृतमज्जनेशो यद्देतयच्चवसर्तप्रजात तस्मात् द्रवणं देहि चित्रम् इन्द्रमरुत्वह्यपाय सोमं यथाचार्याते अभिविश्चतस्य तव प्रणीति तव शौर्यशर्मन्नापि वासन्ति कवयस्व यज्ञा ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसेमतस्रुचो वेनावः सबुज्ञापमास्य विष्टा सतश्च्योनिमदतश्च विवः अधिदेवता प्रत्यदेवता समेताय बृहस्पतिग्रहाय इदं नमः। ॐ रवः शुक्राय भानवे वरद्वं हव्यं मतिं चाग्नये सपोतं यो देव्यानि मानुषाजिनो वंशी अन्तर्विश्वानिग्नाजिगाति इंद्राणी मासनार्सुपत्नीमहमश्रवं नक्षस्या अपरञ्जनरसामरते पतिः इन्द्रं वो विश्वतस्वरि हवामहे जनेभ्यः अस्माकमस्तु केवलः अधिदेवता प्रत्यधिदेवता समेताय शुक्राय इदं नमः। नीलां शन्नो देवीरपिष्टय आपो भवन्तु वीतये संयोरभिस्रवन्तु नः प्रजापते नत्वदेतान्यन्या विश्वा जातानि वरिता बभूव यत्कामास्तेजोहमस्तन्नास्तु वैगस्यामपतयोरयीनाम् इमय्यमः प्रस्तरमाहि सेदाङ्गिरोऽपि पितृभिः संविधानः आत्वामन्द्रा कविषस्तावन्द्रेण हरिषन्मादयस्व अधिदेवता प्रत्यदेवता समेताय भूः भुवः सुवः भूर्भुवः स्वः शनैश्वरम् आवाहयामि स्थापयामि पूजयामि। ॐ गया नश्चित्रा भुवदूती सदा व्रतस्सका गया च ज्येष्ठया व्रता आयङ्गौ प्रश्नसमेतनं मातरं पुनः पितरं च प्रयन्सुवः यत्ते देवी निरतरा भवन्तदामग्रीवास्य वितर्त्यम् इदं ते तद्दिश्याम्याय चोनमध्या तथा जीवः पितुमद्यः प्रमुक्तः अधिदेवता प्रत्यधिदेवता समेताय भूः भुवः सुवः भूर्भुवः स्वः राहुग्रहमावाहयामि स्थापयामि पूजयामि। ॐ केतं गृह्णवन्न केतवेपेशोमर्यापेशते संशद्दरजायताः ब्रह्मा देवानां पदवीः कवीनां ऋषर्वप्राणां महिषा मृगाणां शेन गृद्रा नागस्वतिर्वना नागं सोमः पवित्रमत्ते तिरेबन्न सचित्रचित्रञ्चितयन्तमस्मै चित्रक्षत्रचित्रतं वयोदां चन्द्रं रविं परवीरं बृहन्तं चन्द्रचन्द्राभिर्गृणते युवस्व अधिदेवता प्रत्यधिदेवता समेताय भूः भुवः सुवः भूर्भुवः स्वः केतुग्रहमावाहयामि स्थापयामि पूजयामि।
ఓం ఇంద్రాయ లోకపాలకాయ నమః అగ్నయే లోకపాలకాయం ఆవాహయామి యమం లోకపాలకం ఆవాహయామి నిరుతిం లోకపాలకం ఆవాహయామి వరుణం లోకపాలకం ఆవాహయామి వాయుం లోకపాలకం ఆవాహయామి సోమం లోకపాలకం ఆవాహయామి ఈశానం లోకపాలకం ఆవాహయామి దుర్గాం ఆవాహయామి గణపతయే నమః ఆవాహయామి క్షేత్రపాలాయ నమః ఆవాహయామి వాస్తుపురుషాయ నమః ఆవాహయామి త్రయంబకాయ నమః ఆవాహయామి అభయంకరేంద్రాయ నమః ఆవాహయామి మృత్యవే నమః మృత్యుం ఆవాహయామి మూర్ధాగ్నయే నమః మూర్ధాగ్నిం ఆవాహయామి స్థాపయామి పూజయామి ఆవాహిత దేవతాభ్యో నమః ధ్యాయామి ధ్యానం శనైశ్వరం శనైశ్వరాయ నమః ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి రత్నమయ సింహాసనం సమర్పయామి పాదారవిందయోః పాద్యం పాద్యం సమర్పయామి హస్తేషు అర్ఘ్యమర్ఘ్యం సమర్పయామి ముఖే ఆచమనీయం ఆచమనీయం సమర్పయామి స్థాపయామి స్నానం ఓం విడాదే బహుర్మనుర్యజ్ఞనేర్బృహస్పతిరుక్తా మదానిశకుంషిజద్విశ్వే దేవాసోక్తవాచః పృథివీమాతర్మామాయికుం చేర్మధుమనిష్యే మధుజనిష్యే మధువక్ష్యామి మధువదిష్యామి మధుమతిం దేవేభ్య వాచముద్యాసగం శుశ్రూషేణ్యాం మనుష్యేభ్యస్తం మా దేవా అవంతు శోభాయై పితరోనుమదంతు ఓం శాంతి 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 ఓం నమో భగవతే రుద్రాయ ఓం నమస్తే రుద్రమన్యవవుతోతైషవే నమః నమస్తే స్తదన్వనే బాహుభ్యాముతతే నమః యాతైషు శివతమా శివం బభూవతే ధనుః శివాశరవ్యాయాతవతయానో రుద్రమృడయ యాతే రుద్రశివా తనూరఘోరాపాపకాశినీ తయా నస్తనువాచందమయా గిరిశందాభిచాకషీః యామి శృంగిరిషందాస్థేపి వర్షస్తవే శివాంగిరిత్రతాంకురుమాహి గుంసేః పురుషం జగత్ శివేన వచసా త్వా గిరిశాచ్ఛావదామసి యథా నః సర్వం జగతయక్ష్మకుం సుమనా అసద్ అద్య వోచతే వక్తా ప్రథమో దైవ్యాభిషక్ అహిగృష్ట సర్వా ఆంజంబయన్ సర్వా ఆశ్చయాతు ధాన్యః అసవ్యస్తాంబ్రో అరుణ ఉత బభ్రుస్సుమంగళః ఏ చేమాగం రుద్రా అభితో దిక్షుష్యతాः సహస్రశో వైశాఖం మేడయీమహే అసవ్యో వసర్పతి నీలగ్రీవో విలోహితः ఉతైనన్ గోపా అదర్శన్నుదహార్యః ఉతైనన్ విశ్వాభూతాని సదృష్టో మృడయాతినః నమో అస్తు నీలగ్రీవాయ సహస్రాక్షాయ మీడుషే అతో ఏ అస్య తత్వానోహంతేభ్యో కరన్నమః ప్రముంచదన్వనస్త్వముభయోరాత్మయోర్ధ్యాం యాష్టతే హస్తైషవః పరాతాపగవో వప అవతత్యదనుస్త్వగుం సహస్రాక్షిషతే శుదే నిశీర్య శల్యానాం ముఖా శివో నః సుమనా భవ విజ్జంతనుః ఖపర్దినో విశల్యో బాణవాగం ఉత అనేషన్నస్యేషవ ఆపురస్య నిషంగతిః యాతే హేతిర్మేడుష్టమహస్తే బభూవ తే ధనుః తయాస్మాన్ విశ్వతస్తోమయక్ష్మయా పరిభుజ నమస్తే అస్త్వాయుధాయానాతతాయ దృష్టవే ఉభాభ్యాం ముతతే నమో బాహుభ్యాం తవ తన్మనే పరీతే తన్వనో హేతిరస్మాన్ రణక్తు విశ్వతః అతో య ఇషతిస్తవారే అస్మన్నిదేహితం శంభవే నమః నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్ర్యంబకాయ త్రిపురాంతకాయ త్రికాగ్నికాలాయ కాలాగ్నిరుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శంకరాయ శ్రీమన్మహాదేవాయ నమః నమో హిరణ్యబాహవే సేనాన్యే దిశాంచ పతయే నమో నమో వృక్షేభ్యో హరికేశేభ్యః పశూనాం పతయే నమో నమః సస్పింజరాయ త్రిషీమతే పతీనాం పతయే నమో నమో బభ్లుషాయ వివ్యాధినేన్నానాం పతయే నమో నమో హరికేశాయోపవీతినే
पुष्ठानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विनयक्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्छैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय दावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुबाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषतिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः स्रगाभिभ्यो जगागं सद्यामुष्टतां पतये नमो नमः सिमध्यानक्तञ्जरद्यःस्पृन्तानां पतये नमो नमः नक्तञ्जरद्यःस्पृन्तानां पतये नमो नमः उष्णेशिने गिरिचराय कुलुञ्चानां पतये नमो नमो ईशमध्योदन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदानेभ्यश्च वो नमो नमः आयच्छद्य विसजद्यश्च वो नमो नमोऽस्यद्ध विद्यद्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्य जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः समाभ्यः समापदिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपदिभ्यश्च वो नमः नमः आव्यादिनीभ्यः विविद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रगम्हतेभ्यश्च वो नमो नमः कृच्छेभ्यः गर्त्सपदिभ्यश्च वो नमो नमो व्रातेभ्यः व्रातपदिभ्यश्च वो नमो नमो गणेभ्यः गणपतिभ्यश्च वो नमो नमो विरूपेभ्यः विश्वरूपेभ्यश्च वो नमो नमो महद्याक्षुल्लकेभ्यश्च वो नमो नमो रतेभ्यश्च वो नमो नमो रतेभ्यः रतपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेतृभ्यश्च वो नमो नमः स्थक्षद्योरधकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो पुण्यष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषगद्भ्यो तन्वगर्भ्यश्च वो नमो नमः मृगैभ्यश्च निभ्यश्च वो नमो नमः श्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मेढुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च चिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्ण्याय च पस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय च विन्दते च नमो वर्मिणे च वरोतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्टवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रुतिमते च नमस्तीक्ष्णे शवे च युतिने च नमः स्वायुधाय च सदन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः शोध्याय च रस्याय च नमो नाद्याय च वैशुन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यः
हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च कूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाध्याय च नमः शुष्प्याय च भेन्याय च नमः शिगत्याय च प्रभाष्याय च ॐ इम हिरण्याय ॐ नमो हिरण्याय च परपत्याय च नमः कुकुंशिलाय च क्षेणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदय्याय च निवेश्याय च नमः पाकं सव्याय च नमः षष्ट्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्ण्याय च सूर्ण्याय च नमः पर्ण्याय च परुणशद्याय च नमोपगुरमाणाय च विघ्नते च नमः खिदते च प्रखिदते च नमो वह्यरिकेभ्यो देवानागमृतयेभ्यो नमो विक्षीणकेभ्यो नमो विच्छिन्मत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अंधसस्पते दरिद्रनीललोहित येषां पुरुषाणां येषां पशूनां माभेर्मा रोमो येषां किञ्चनाममत् या ते रुद्रशिवा तनु शिवा विश्वाः पेशुजी शिवा रुद्रस्य पेशुजी तया नो मृडजीवसे इमागं रुद्राय तपसे कपर्दिने क्षेद्वीराय प्रवरामहे मतिं यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृतिक्षेद्वीराय नमसा विधेमते यश्चञ्चयोश्च मनुरायजे पिता ततः श्यामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वतीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीर्षः मानस्तोके तनये मान आयुषि मानो गोषुमानो अश्वेषुरीर्षः वीरान्मानो रुद्रभामितोपतीरविश्वन्तो नमसा विधेमते आरात्ते गोग्न उत पूरुषग्ने क्षेद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रोह्यता च नः शर्म यच्चद्विपरः स्तुयश्रुतं सदैयुवानं मृगन्न भीममुपहत्तमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्योपन्तु सेनाः परिणो रुद्रस्य हेतर्वृणक्तु परित्वेषस्य दुर्मतिर्घायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकायतनयाय मृडया मीडुष्टमशिवो नः सुमना भव परमे वृक्ष आयुधन्निदाय कर्तिं मसान आचर पिनाकं बिभ्रदागहि विकिरिरविलोहित नमस्ते स्वभगवः यास्ते सहस्रगं हेत्य योन्यमस्मन्यो बन्धुताः सहस्राणि सहस्रदा बाहोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषाकं सहस्रयोजने वतन्मा तन्मसि अस्मिन् महत्यर्णवे एन्तरिक्षे बभा अधि नीलग्रीवाश्रितिघण्टाः शर्वा अधः क्षमाचुराः नीलग्रीवाश्रितिघण्टा दिवगो रुद्रापुष्यिताः ये वृक्षेषु हस्तिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो वशिकासः कपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पताम्पतिरक्षय ऐलभृताय व्युतः ये तीर्थानि प्रचरन्तस्रकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागं सहस्रयोजने वतन्मान्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्य दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोद्वास्थेभ्यो नमस्ते न मृडयन्तु तेयं ग्रीष्मो यश्च नोद्वेष्टितम् ओजं वेददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नव्यो अप्सुयोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि अश्वसुधन्मायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रं नमो बिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशजोऽयं शिवादिमर्षणः एते सहस्रमयितं भाषा मृत्योर्मृत्याय हन्तवे
तान्यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा ओं नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येन आप्यायस्व औषधा शिवूम् अग्ना विष्णो सजोषधेमा वर्धन्तु वाङ्गिरः तिम्नेर्वाजे विरागतम् वाचश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे दीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे बाणश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आदितञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च मे आत्मा च मे तनूश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठ्यञ्च म आदिपुत्यञ्च मे मन्यश्च मे वामश्च मे अम्बश्च मे अम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे द्रागु वर्ष्मा च मे द्रागुया च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगश्च मे धनञ्च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भूतिश्च मे सुगञ्च मे सुपतञ्च म वृद्धञ्च म वृद्धिश्च मे क्लृप्तञ्च मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमरसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे दर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मरुतञ्च मे ऋतञ्च मे क्ष्मञ्च मे नामेश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे वयञ्च मे सुगञ्च मे शेनञ्च मे सूषा च मे सुदिनञ्च मे ऊर्च मे सूर्ता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे चैत्रञ्च म उद्भिद्यञ्च मे रयिश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुज मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षतिश्च मे कूयवाश्च मे अन्नञ्च मे ह्यश्च मे विरिहयश्च मे वाश्च मे महशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे वसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीबाराश्च मे अश्मा च मे मृत्तिका च मे गिरिवयश्च मे पर्वताश्च मे सिगताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीशञ्च मे त्रपञ्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च म आपश्च मे वीरुतश्च म ओषधयश्च मे कृष्णपच्चञ्च मे कृष्णपच्चञ्च मे ग्राम्याश्च मे पशुवारण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुष मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे हेमश्च मे इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे दाता च म इन्द्रश्च मे विष्णश्च म इन्द्रश्च मे श्विनी च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देव इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षञ्च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगंशश्च मे रश्मिश्च मेधाधिपतिश्च उपागंशश्च मे अन्तर्यामश्च मे इन्द्रवायुवश्च मे इंद्रावरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ते च म आग्रेणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे तिग्राह्याश्च मे ऐन्द्राग्निश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सरस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे इद्मश्च मे परिश्च मे वेदिश्च मे दृष्ण्याश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाश्च मे ऋषवणै च मे द्रोणकलशश्च मे वायुव्यानि च मे भूतपृच्च म आदमनीयश्च मे आग्नेयेद्रश्च मे हविर्दानञ्च मे ग्रहाश्च मे सदश्च मे पुरोडाशाश्च मे पशुदाश्च मे ववर्धश्च मे स्वगाकारश्च मे अग्निश्च मे कर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दिदिश्च मे द्यौश्च मे शक्वरीरङ्गलयोर्दिशश्च मे यज्ञेन कल्पन्तां ऋक्च मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतञ्च मे व्रतञ्च मे होरात्र्यो वृष्ट्या बृहद्रदन्तरे च मे यज्ञेन कल्पतां गर्भाश्च मे वत्साश्च मे त्रवी च मे दित्यवाच्च मे दित्यौही च मे पंचाविश्च मे पंचावी च मे
त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे वष्टवाच्च मे वष्टौही च मे उक्षा च मे वशा च मे वृषभश्च मे वेहयश्च मे नड्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पन्तां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे त्रिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुश्चत्वारिंशश्च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्च कृतश्च सुवश्च मूर्धा च व्यष्ण्यश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च ओं मिडादे बहुर्मनुर्यज्ञनेर्बृहस्पतिरुक्ता मदानि शुकुंसि यद्विश्वे देवासु उक्तवाचः पृथिवीमातर्नाम इगुंसीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यः वाचमुद्यासकं च श्रोषेण्या आं मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरो अनुमदन्तु ओं शान्तिः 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 ओं जातवेदसे सुनमाम सोममराति यतो निदहाति वेदः सनः पर्षदति दुर्गाणि विश्वानादेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मबलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतलसितलसे नमः अग्ने तुम्बारयानव्योऽस्मान् स्वस्ति वरति दुर्गाणि विश्वा ओषवत्ते बहुनारविर्वे भवातोकायतनयाय संयोः विश्वानिनो दुर्गः जातवेदस्यं नन्दनावादरिदातिपरुषि अग्ने त्रिवन्मनसा गृणानो अस्माकं बौद्ध्यपिता तनूनां वृतनादितकं सहमानमुग्रमग्निगुं होयम परमाः सदस्तात् सनः पर्षदति दुर्गाणि विश्वाक्षामद्देवोऽतिदुरितात्यग्निः स्नानं समर्पयामि स्नानानन्तरे पुनराजमनीयं समर्पयामि वस्त्र उपवेदाभरणार्थे ಅದಕ್ಕೆ ಈ ಕಡೆ ಇರಬೇಕು ಅದು वस्त्र उपवेदाभरणार्थे कुसुमाक्षदान् समर्पयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमचूर्णं समर्पयामि हरिद्रामङ्गले काली गृहीता मुनिदैवतैः मातृग्रहाणसंस्थिग्नामुखचन्द्रानुरञ्जनीं हरिद्राचूर्णं समर्पयामि कुङ्कुमं सर्वसौभाग्यं सूचकं फालभूषणं स्वीकुरुष्व जगन्मातर्जबाकुसमसन्निभं कुङ्कुमचूर्णं समर्पयामि अक्षतान्दबलाकारान् चालीतुण्डल गणेशाय नमस्तुभ्यम् अनन्ताय नमस्तुभ्यम् अक्षतां प्रतिरक्षताम् अक्षतान् समर्पयामि नाम पूजां करिष्ये ओं शनैश्वराय नमः शान्ताय नमः सर्वाभीष्टप्रदायिने नमः शरण्याय नमः वरण्याय नमः सर्वेशाय नमः सौम्याय नमः सुरवन्द्याय नमः सुरलोकविहारिणे नमः सुखासनोपविष्टाय नमः सुन्दराय नमः गणाय नमः गणरूपाय नमः गणाभरणधारिणे नमः गणसारविलेपाय नमः कद्योताय नमः मुन्दाय नमः मुन्दचेष्टाय नमः ओं महनीयगुणात्मने नमः मर्त्यभावनपादाय नमः महेशाय नमः छायापुत्राय नमः शरवाय नमः शततोणीरधारिणे नमः चरस्थिरस्वभावाय नमः चञ्चलाय नमः नीलवर्णाय नमः नित्याय नमः लीलाञ्जनविभाय नमः नीलाम्बरदभूषणाय नमः निश्चलाय नमः वेद्याय नमः विधिरूपाय नमः विरोधाधारभूमये नमः वेदास्वरस्वभावाय नमः वज्रदेहाय नमः वैराग्यदाय नमः वीराय नमः वीतरोगभयाय नमः विपत्परम्परेशाय नमः विश्ववन्दाय नमः गृध्रवाहनाय नमः गूढाय नमः कूर्माङ्गाय नमः कुरूपिणे नमः कुत्सिताय नमः गुणाढ्याय नमः गोचराय नमः विद्यामूलनाशनाय नमः विद्यास्वरूपिणे नमः आयुष्यकारणाय नमः आपदुर्दत्रे नमः विष्णुभक्ताय नमः वशिने नमः विविधागमवेदिने नमः विधिविस्तुत्याय नमः वन्द्याय नमः विरूपाक्षाय नमः वरिष्ठाय नमः गरिष्ठाय नमः वज्राङ्कुशधराय नमः
वरदाभयस्थाय नमः वामनाय नमः ज्येष्ठापत्न्यसमेताय नमः श्रेष्ठाय नमः मितभाषिणे नमः कष्टौगनाशकर्त्रे नमः पुष्टिदाय नमः स्तुत्याय नमः स्तोत्रगम्याय नमः भक्तिवश्याय नमः भावनाय नमः भानुपुत्राय नमः भव्याय नमः पावनाय नमः धनुर्मण्डलसंस्थाय नमः धनदाय नमः धनुष्वते नमः तनुप्रकाशदेहाय नमः तामसाय नमः अशेषजनवन्द्याय नमः विशेषफलदायिने नमः वशीकृतजनेशाय नमः पशूनां पतये नमः खेचराय नमः खगेशाय नमः घननीलाम्बराय नमः काठिन्यमानसाय नमः आर्यगणस्तुत्याय नमः नीलच्छत्राय नमः नित्याय नमः निर्गुणाय नमः गुणात्मने नमः निरामयाय नमः निन्द्याय नमः वन्दनीयाय नमः धीराय नमः दिव्यदेहाय नमः दीनार्त्यहरणाय नमः दैन्यनाशकराय नमः आर्यजनगण्याय नमः क्रूराय नमः क्रूरज्येष्ठाय नमः कामक्रोधकराय नमः कलत्रपुत्रशत्रुत्वकारणाय नमः परपोषितभक्ताय नमः रवीतिवराय नमः भक्तसङ्गमनोभीष्टफलदायकाय नमः श्रीमच्छनेश्वराय नमः अष्टोत्तरशतनामावलिपूजान् समर्पयामि अथ धूपमाघ्रापयामि ओम ओम मनस्पतिरसोत्तम नागंधाक्षो धूपोत्तमः आघ्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् दशाङ्गं गुग्गुलं धूपं सुगन्धं च सुमनोहरं कपिलाकृतसंयुक्तं धूपोऽयं प्रतिगृह्यताम् देवताभ्यो नमः ओम मनस्पतिरसोत्तम नागंधाक्षो धूपोत्तमः आघ्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् आवाहित देवताभ्यो नमः वनस्पतिधूपं समर्पयामि धूपानन्तरे प्रत्यक्षदीपं साज्यं त्रिवर्तिसंयुक्तं मन्निना योजितं मया ग्रहाणमङ्गलं दीपं त्रैलोक्यं तिमिरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मान्नरकात् घोरा दिव्यज्योतिर्नमोऽस्तु ते ॐ प्रोक्ष परिशुच्य मण्डलं कृत्वा तदुपरि नैवेद्यपात्रे निधाय ओम अपवित्रः पवित्रो वा सर्वावस्थांगतो पिब यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः आवाहित देवताभ्यो नमः उद्बालेन्नैवेद्यं निवेदयामि देवताभ्यो नमः प्रथमात्मने नमः स्वाहा द्वितीयात्मने नमः स्वाहा तृतीयात्मने नमः स्वाहा तुरीयात्मने नमः स्वाहा पंचप्राणात्मने नमः स्वाहा कृपया परिगृह्यतां स्थापित पचबाले नैवेद्यं विसर्जयामि पूगीफलसमायुक्तं नागवल्लीधरीर्तं चूर्णं कर्पूरसंयुक्तं ताम्बूलं प्रतिगृह्यतां हिरण्यगर्भाय नमः सुवर्णपुष्पदक्षिणान् समर्पयामि देवताभ्यो नमः अधिकपुण्यफलावाप्त्यर्थे मङ्गलनीराजनं करिष्ये ओम विश्वतश्चक्षुरुत विश्वतो मुख विश्वतो हस्तौत विश्वतस्थात् संबाहुभ्यान्नमतिकम्बरत्रयर्थावा प्रतिवेदनयं देवैकः हिरण्यपात्रं मधु पूर्णं ददाति मधुव्योसानेते एकदा ब्रह्मणोपहरति एकदैव यजमान आयुस्तेजो ददाति देवताभ्यो नमः मंगलनीराजनं समर्पयामि देवता रक्षाञ्जलसा गृह्णामि हर नमः पार्वतीपतये हर हर महादेव श्रीमद्रमारमण गोविंद गोविंद
अंबा माता की जय। मंत्रपुष्पाञ्जलिम्बोजाम्योनत्वादिक्यपूर्णम् ददामि देवदेवेश मन्त्रोच्चारणपूर्वकम् मन्त्रपुष्पाञ्जलिं समर्पयामि। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां जगदीश्वर। आत्मप्रदक्षिण नमस्कारान् समर्पयामि। ओम आवाहित देवताभ्यो नमः। प्रसन्नार्घ्यं समर्पयामि। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्वरम्। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परादं विहितमहविहितं वा सर्वमेतच्छमस्व। जय जय करुणाब्धे श्री महादेव शंभो। देवताभ्यो नमः। मनसोऽभीष्ट प्रार्थनान् समर्पयामि। अनया पूजा भगवान् सर्वात्मकः देवता प्रीयतां तत्सत्। ज्वलितं मन्दे जातवेदं हुताशनं सुवर्णवर्णमलनं समिद्धं विश्वतोमुखं नित्यज्ञं प्रणम्य अग्नये नमः। हरिद्राचूर्णं समर्पयामि। कुङ्कुमचूर्णं समर्पयामि। अक्षतान् समर्पयामि। अक्षतान् समर्पयामि। यज्ञेश्वराय नमः। तत्पात्रे साक्षादमासिच्य ईशान्यान्निधाय प्रोक्षित इन्धनानि निक्षिप्य वेणुतमन्या प्रज्वाल्य अन्वादध्यात्। ओम शुभाभ्यां शुभे शोभने मुहूर्ते अद्य ब्रह्मणा द्वितीयपरार्धे श्रीहरेः श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे शम्भोद्दीपे वरदखण्डे भारतवर्षे महान्मेरो शुभदक्षिणे पार्श्वे श्रीमद्गोदावर्याः शुभदक्षिणे तीरे गोकर्णमण्डले गोराष्ट्रदेशे भास्कर क्षेत्रे सख्यपर्वते कल्याणनगर्यामस्मिन् काले व्यवहारिके प्रभवाते षष्ठे संवत्सराणां मध्ये मंगलकर विश्वावसु नाम संवत्सरस्य शुभवार शुभनक्षत्र शुभकर्ण एवं गुण विशेषण विशिष्टायां पुण्यायां पुण्यकाले महापुण्य शोभादितौ पूर्वे संकल्पित प्रकारेण हवनाख्यं कर्म करिष्ये। ओम कर्मा पूर्विकं तंत्रं चतस्रस्सामि दैन्यः अग्निशोमावाज्यभागौ बलवर्धनो नामाग्निः चरुरहविः श्री तत्तदेवता प्रीत्यर्थे शनैश्वर देवता प्रीत्यर्थे आज्य मंत्र संज्ञा मांत्रोनिक्यो देवता यदांग देवता प्रधान देवता अत्र सन्निहिताः सन्तु सांगोपांगेन सद्यो यक्षतंगन्वादानं करिष्ये। ओम भूः ओम भुवः ओम सुवः ओमो न अतिदर्पणे न यज्ञमुपयाहि विद्वान् विश्वाग्नेभिः चोभिहत्या चत्रोहिता मापरा भोजनानि तुपस्थाय सजलेन हस्तेन प्रदक्षिणक्रमेण ईशान्यादारभ्य ईशान्यपर्यन्तं त्रिक्परिसमोक्ष्य त्रिक्पर्युक्षा परिस्तृणाति। ओम देवस्य त्वाचविदः प्रतवेश्वरार् बाहुभ्यां भूष्णोस्ताभ्यां भूर्भुवस्वाग्नाय हिविते गणानो विदाते निहोतास्य परिषि पूर्वपरिसरणयोः परिकुर्यात् पात्रागस्त्योरधः प्रोक्षणे पात्रमुत्तानं कृत्वा उदग्रे पवित्रे निधायाद्भिः पूरयित्वा अंगुष्ठोपनिष्ठिकाभ्यां पवित्रे गृहीत्वा विच्छिद्य तिरुत्पोयात् पात्राण्युत्तानानि कृत्वा द्रव्यपात्रे निधाय द्रव्यं निरवपते। ओम देवस्य त्वाचविदः प्रतवेश्वरार् बाहुभ्यां भूष्णोस्ताभ्याम् ओम शनैश्वरायुष्टनरोपामि। ओम देवस्य त्वाचविदः प्रतवेश्वरार् बाहुभ्यां भूष्णोस्ताभ्यां शनैश्वरायुष्टनरोपामि। ओम देवस्य त्वाचविदः प्रतवेश्वरार् बाहुभ्यां भूष्णोस्ताभ्यां शनैश्वरायुष्टनरोपामि। ओम देवस्य त्वाचविदः प्रतवेश्वरार् बाहुभ्यां भूष्णोस्ताभ्यां शनैश्वरायुष्टनरोपामि। तूष्णीं चतुर्थं पूर्णाहुति तूष्णीं चतुर्थं देवस्य त्वाचविदः प्रतवेश्वरार् भूष्णोस्ताभ्यां शनैश्वरायोजुष्टं प्रोक्ष्यामि उत्तरदा साध्यताज्यस्थालीं निधाय आज्यं मिलीनमपि यज्ञामतिश्रित्य तस्मिन् आज्यमानीय उत्तरस्थितानङ्गारान् भस्मनासः कल्पयित्वा अंगुष्ठपर्वमात्रके द्वेतर्भाग्रे प्रक्षिद्या प्रक्षाళ్याज्य प्रत्यस्य पूर्वाविद्योतनकुशाभ्यामेव पुनरविद्योत्य अपौपस्पृश्य अन्येन कुशद्वयेन आज्यम् अविश्यात्रिपर्यज्ञकरणं कृत्वा कर्षन्निव उदगुद्वास्याङ्गारान् अग्नौ प्रत्यस्य अंगुष्ठोपकनिष्ठिकाभ्यां पवित्रे गृहीत्वा विच्छिद्य त्रुत्पोयात् अद्भिः सर्गस्पृश्य प्राग्रे अग्नावनुप्रहरते सुर्वेण द्रव्यमभिगार्य उदगुद्वास्य अग्न्याज्योर्मध्ये स्थापयन्नीत्वा प्रतिष्ठितम् अभिगारयते स्वाहा आजुषस्वनः समिरमग्ने दिशो च बृहद् सूर्यस्य उन्मदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवस्सवितः प्रसोवा ओम अग्नये नमः जातवेदसे नमः सवोचसे नमः जराप्रभवे नमः
पंक्तिरासे नमः विसर्पिणे नमः मध्ये श्रीयज्ञपुरुषाय नमः ओम अग्निं प्रज्वलितं वन्दे जातवेदं मुदाचनं सुवर्णवर्णमलनं समिद्धं विश्वतोमुखम् इत्यग्निं प्रणम्य एकं द्वे त्रीणि चत्वारि तमिदो गणयित्वा अग्निमलङ्कृत्य स्वयमलङ्कृतः अग्रामध्यामूलान्यविगार्य ओम चत्वारि शृङ्गात्रयो अस्य पादात् द्वे शीर्षे सप्तास्तादो अस्य त्रिधा बुद्धोर्षभोरवेद महोदेवो मर्त्यागम् आविवेशोम संकल्पितकर्मणे चतस्रस्मिदमादास्य आदस्व ओम अग्नये स्वाहा अग्नयेदन्नोम सोमाय स्वाहा असोमायदन्नोम भू स्वाहा अग्नयेदन्नोम ओन्सरि पोज माडि भू स्वाहा अग्नयेदन्नोम भू स्वाहा वायुवेदन्नोम सुव स्वाहा सूर्यायदन्नोम भूर्भुवस्व स्वाहा प्रजापतय इदन्नमः ओम शन्नो देवीर्पिष्टयापोपमन्तु पीतये संयोरभिस्रवन्तु न स्वाहा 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 शनैश्वराय इदन्न मम प्रजापतेन त्वदेतान्निन्या विश्वा जातानि परितापभूव यत्कामास्तेजो हमस्तन्नास्तवयज्ञस्यामपतयोरेणाग्रस्वाहा ओम प्रजापतेन त्वदेतान्निन्या विश्वा जातानि परितापभूव यत्कामास्तेजो हमस्तन्नास्तवयज्ञस्यामपतयोरेणाग्रस्वाहा ओम प्रजापतेन त्वदेतान्निन्या विश्वा जातानि परितापभूव यत्कामास्तेजो हमस्तन्नास्त्वयज्ञस्यामपतयोरेणाग्रस्वाहा ओम यमय्यमः प्रस्रमाय सेदाङ्गिरापितरभिः संविधानः आत्मामन्द्रा आकविशस्तावहन्त्रेणाराजन्नविषामादयस्व स्वाहा ओम यमय्यमः प्रस्रमाय सेदाङ्गिरापितरभिः संविधानः आत्मामन्द्रा आकविशस्तावहन्त्रेणाराजन्नविषामादयस्व स्वाहा ओम यमय्यमः प्रस्रमाय सेदाङ्गिरापितरभिः संविधानः आत्मामन्द्रा कविशस्तावहन्त्रेणाराजन्नविषामादयस्व स्वाहा शनैश्वराय प्रजापतय इदन्न मम ओम अग्नये नमः नम पृथिव्यात्तने नमः गन्धं कल्पयामि हम आकाशात्तने नमः पुष्पं कल्पयामि यं वायुवात्तने नमः धूपं कल्पयामि नम तेजोमयात्तने नमः दीपं कल्पयामि अमृतात्तने नमः नैवेद्यं कल्पयामि हम परमात्तने नमः पंचोपचार पूजान् समर्पयामि अत पूर्णाहुतिः
ఓం ఇదం ఫలం మయా దేవా స్థాపితం పురతస్థవ తేన మే సుఫలావాప్తిర్భవేజ్జన్మని జన్మని స్వాహా ఓషధేభ్యః ఇదన్న మమ ఓం యజ్ఞ యజ్ఞం గచ్చ యజ్ఞపతిం గచ్చ స్వాయోనిం గచ్చ స్వా ఏషతే యజ్ఞో యజ్ఞపతే సాసు ఉక్తవాచస్సుతే రస్వాహ దేవా గాతువిదో గాతుం విత్వా గాతువిదమనసస్పద ఇమన్నో దేవదేవేషు యజ్ఞగ్గ స్వాహ వాచ స్వాహ వాచేధా స్వాహ ఓం మూర్ధానం దివో అరతిం ప్రతివ్యాపయేష్వ నరమృతాయ జాతమగ్నిం కవికం సంరాజమతిథిం మాసన్నాపాత్రం జనయంత దేవా స్వాహ మూర్ధాగ్నయ ఇదన్నోమ పూర్ణాహుతిముత్తమాంజుహోతి సర్వం వై పూర్ణాహుతిః సర్వమేవాప్నోతి అతోయం వై పూర్ణాహుతిః అస్యామేవ ప్రతితిష్ఠతి ఓం విశ్వతశ్చక్షురుత విశ్వతో ముఖ విశ్వతో హస్తౌత విశ్వతస్థాద్ సంబాహుభ్యాన్నమతిదం పరత్రైర్భ్యావా పృథివీ జనయం దేవైకః హిరణ్యపాత్రం మతో పూర్ణం దదాతి పృథివ్యోసానేతి ఏకదా బ్రహ్మణోపహరతి ఏకదైవేజమాన్ ఆయుస్తేజో దదాతి మంగళనీరాజనం సమర్పయామి దేవతారక్షాంచిరసా గృహ్ణామి హర నమః పార్వతీపతయే హర హర మహదేవ దేవతాభ్యో నమః పోజ్ ಮಾಡಿ దేవతాభ్యో నమః మంగళనీరాజనం సమర్పయామి దేవతారక్షాంచిరసా గృహ్ణామి హర నమః పార్వతీపతయే హర హర మహదేవ మంత్రపుష్పాంజలిం సమర్పయామి ప్రదక్షిణ నమస్కారాన్ సమర్పయామి ప్రసన్నార్ఘ్యం సమర్పయామి ప్రార్థనాన్ సమర్పయామి యస్య స్మృత్యా జనా మోక్షాతవ పూజా క్రియాదిషు న్యూనం సంపూర్ణనాయాది సద్యో వందే తముచ్యుతం మంత్రహీనం క్రియాయేనం భక్తేనం సురేశ్వరాయ పూజితం మయా దేవ పరిపూర్ణం తదస్తు మే అజ్ఞానాద్వా ప్రమాదాద్వా వైకల్యా స్యాదనస్య వా అన్యోన్యం తృప్తం చాతస్వం ఛందమరసి కృతవర్తమాన కాల వ్యవహారికే విశ్వావసో నమ సరస్య చరిత శ్రీ హోమన్ కర్మణ శ్రీ పరమేశ్వర ప్రియతాం శ్రద్ధాం మేధామి ప్రజ్ఞాం విద్యాం బుద్ధిం శ్రియం బలం ఆయుష్యం తేజమారోగ్యం దేహి మే పరమేశ్వర ప్రసీద ప్రసాదాన్ దేహి సుప్రసాదో అస్తు యజ్ఞేశ్వరాయ నమః కలశస్థ దేవతాభ్యో నమః యాంతు దేవగణాః సర్వే పూజామాదాయ మత్కృతాం ఇష్టకామ్యార్థ సిద్ధ్యర్థం పునరాగమనాయ చ యథాస్థానం ఉద్వాసయామి।